ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु शैशिकप्रकरणे भवामः। शैशिकप्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चविंशः पाठः गतपाठः प्रवृत्तः। पञ्चविंशे पाठे अस्मिन् वयं तत्र सर्वादौ सूत्रं पठितवन्तः। देविका शिंशपादित्यवाड्दीर्घसत्रशेयसामात् इति तस्य सूत्रस्य च अर्थः अस्माभिः दृष्टः। यत् देविकादीनां येषां पञ्चानां वृद्धिप्राप्तौ आदेः अचः आत् इति आदेशः भवति। ङिति णिति किति च प्रत्यये परतः। ततः तत्र दाविकम् इति एकं रूपं साधितं। देविकाकूले भवाः दाविकाकूलाः शालयः इति अपरं रूपं साधितं। शंशपायाः विकारः शांशपः चमसः, तत्र शांशपः इति रूपं साधितं। ततश्च दित्यौहः इदं दात्यौहम् इति साधितं। दीर्घसत्रे भवं दार्घसत्रम् इति साधितं। श्रेयसी भवं श्रायसम् इति रूपं च तत्र साधितं। ततः परं तत्र ग्रामात् पर्जनपूर्वात् इति किञ्चन सूत्रम् अस्माभिः पठितं। परि अनु इति एतत् शब्दद्वयपूर्वकः ग्रामशब्दः अव्ययीभावसमासयुक्तः यदि तस्मात् तर्हि तत्र भवः इत्यस्मिन् अर्थे तत्र ठञ् इति प्रत्ययः भवति। पारिग्रामिकः आनुग्रामिकः इति रूपद्वयं तत्र अस्माभिः साधितं। ततः जिह्वामूलाङ्गुलेच्छः इति सूत्रम् अस्माभिः पठितं। जिह्वामूलीयम् अङ्गुलीयम् इति रूपद्वयं साधितं। तत्र जिह्वामूलिति शब्दात् अङ्गुलिशब्दात् च तत्र भवः इत्यस्मिन् अर्थे च प्रत्ययः भवति इति तस्य अर्थः अस्माभिः दृष्टः। ततः तत्र सूत्रम् अग्रिमम् अस्माभिः पठितं। वर्गान्ताच्च इति। वर्गान्तः यदि शब्दः तस्मात् तत्र भवः इत्यस्मिन् अर्थे च प्रत्ययो भवति। कवर्गीयम् इति रूपम् अस्माभिः पठितं। ततः सूत्रान्तरम् अस्माभिः पठितं यत् अशब्दे यत्खावन्यतरस्याम् इति। नाम वर्गशब्दः यदा शब्दवाचको न भवति तदा तस्मात् यत्खौ इति प्रत्ययौ विकल्पेन भवतः पक्षे च प्रत्ययोऽपि भवति। अतः क्रमेण तत्र रूपत्रयं सिद्धं भवति समाने एव अर्थे इति कृत्वा मद्वर्ग्यः मद्वर्गीणः मद्वर्गीयः इति इमानि रूपाणि तत्र साधितानि। ततः शब्दार्थे तु कवर्गीयः इत्येव उदाहरणं भवति इति अस्य सूत्रस्य प्रत्युदाहरणमपि दृष्टम्। अशब्दे किं कवर्गीयो वर्णः एवं रीत्या। ततः परं तत्र अग्रिमं सूत्रं पठितं कर्णललाटात् कनलङ्कारे इति। तस्मात् तेन सूत्रेण कर्ण इति शब्दात् ललाट् इति शब्दात् च कन् इति प्रत्ययो भवति अलङ्कारार्थे इति अर्थः अस्माभिः तत्र दृष्टः। ततश्च तत्र कर्णिका ललाटिका इति रूपम् अस्माभिः साधितम् अलङ्कारे अर्थे। कर्णे भवः अलङ्कारः कर्णिका इति भवति। स्त्रीत्वं तत्र लोकात् भवति इति व्याख्यात्रा उक्तमेव।
ततश्च ललाटिका इत्यपि रूपं दृष्टं, रूपद्वये अपि कनिसति। तत्र प्रत्ययस्थात्कात् पूर्वस्यादिदाप्यसुपः इत्यनेन सूत्रेण इत्थमपि अस्माभिः दृष्टम्। ततः परं सूत्रम् अस्माभिः पठ्यमानं च वर्तते, तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः इति। अस्य सूत्रस्य पदच्छेदः, अर्थः इत्यादिकं सर्वम् अस्माभिः दृष्टं। तत्र तस्य व्याख्यानः इति विग्रहे व्याख्यातव्यग्रन्थप्रातिपदिकात् षष्ठ्यन्तात् भवः इत्यस्मिन् अर्थे, तत्र भवः इत्यस्मिंश्च अर्थे सप्तम्यन्तात् प्रातिपदिकात् यथाविहितं प्रत्ययाः स्युः इति अर्थः अस्माभिः अस्य सूत्रस्य दृष्टः। समीचीनं। तत्र तस्य व्याख्यानः इत्यस्मिन् अर्थे तु तत्र सुपां व्याख्यानः सौपः ग्रन्थः इति एकं रूपं दृष्टं, सौपः ग्रन्थः। तिङां व्याख्यानः ग्रन्थः, तैङः ग्रन्थः इत्यपि अपरं रूपं दृष्टं। कृतां व्याख्यानः ग्रन्थः, कार्तः ग्रन्थः इत्यपि रूपान्तरम् एकम् अस्माभिः तत्र दृष्टम्। एवञ्च इमानि त्रीणि रूपाणि तत्र अस्माभिः पठितानि। ततः एतावान् विषयः पठितः, एतत् सूत्रं पठ्यमानम् अस्ति। गतपाठस्य अन्ते व्याख्यायाः च पङ्क्तिः इत्थम् आसीत्। कृतां व्याख्यान इत्यर्थः अणि आदिवृद्धौरपरत्वं, कार्त् इति रूपसिद्धिः प्रसङ्गं यावत् अस्माभिः गतपाठे पठितम्। समीचीनं। ततः अग्रे इदानीम् अस्माकीने क्रमे षड्विंशः पाठः भवति आरब्धः अस्य तद्धितेषु विद्यमानस्य शैषिकप्रकरणस्य। तत्र अग्रे कथयति, पश्यन्तु, भवार्थे उदाहरति। भवार्थे इदानीम् अग्रे उदाहरणं प्रस्तौति। किं? सुप्सुभवं सौपं, मूले पश्यन्तु खलु, सुप्सुभवं सौपं। समीचीनं। नाम अर्थद्वयं खलु एतेन सूत्रेण आदाय अग्रे प्रवर्त्यमानं वर्तते। पूर्वं तु सुपां व्याख्यानः ग्रन्थः, सौपः ग्रन्थः, तत्र भवः इत्यस्मिन् अर्थे अपि अत्र उच्यमानं वर्तते। समीचीनम्। अतः सुप्सुभवं सौपम् इति अधुना अस्ति अत्र उच्यमानम्। तर्हि तदेव सुप् इति सप्तम्यन्तात्, सुप् शब्दात् अत्र सुप् प्रत्ययः भवति। पश्यन्तु, सुपपि शब्दोऽपि सुपेव, प्रत्ययोऽपि सुपेव। तस्मात् सप्तम्यन्तात् प्रकृते सुप्सुभवम् इत्यस्मिन् अर्थे तत्र भवः इत्यनेन औत्सर्गिकः अण् भवति। अतः सौप अ मेलनेन सौप, सु अं पूर्वरूपादिकं विधाय सौपम् इति रूपं सिद्धं भवति। सम्यक् व्याख्याता तत्र कथयति, न च तस्येदं तत्र भवः इत्याभ्याम् एव सिद्धत्वात् इदं सूत्रं व्यर्थमिति वाच्यम्। एवं खलु। तर्हि किं भोः, तत्र भवः इत्यस्मिन् अर्थे अपि अत्र उदाहरणं देयं, तत्तु तत्र भवः इत्यनेन अपि खलु सिद्ध्यति। अपि च तस्य व्याख्यानः ग्रन्थः सौपः, अथवा तस्य सुपां व्याख्यानः सौपः, तिङां व्याख्यानः तैङः, कृतां व्याख्यानः कार्तः इत्येवं रीत्या यद् भवद्भिः उच्यमानं वर्तते,
तत्तु तस्येदमित्यनेन एव साधयितुं शक्यते। सुप्सु भवमिति च तत्र भवः इत्यनेन साधयितुं शक्यते, एवं खलु। साधयितुं शक्यते इति न वाच्यम् इति उच्यमानं वर्तते उत्तरपक्षेण। तथा भ्रान्तिर्मास्तु इति न चेति वाच्यम्। एवम् उक्त्वा इदं सूत्रम्, इदं नाम तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः इति सूत्रं व्यर्थम् इति न वाच्यं। कुतः कथयति? अर्थद्वयनिर्देशस्य अपवादभूतवक्ष्यमाणठयादिविधानाय आवश्यकत्वादिति भाष्ये स्पष्टम् इति। नाम प्रकृते अर्थद्वयस्य निर्देशस्य, अर्थद्वयनिर्देशः यः कृतः वर्तते, अर्थद्वयस्य यः निर्देशः प्रकृतसूत्रे कृतः वर्तते, तस्य अर्थद्वयनिर्देशस्य कथयति अपवादभूतवक्ष्यमाणठयादिविधानाय। नाम अग्रे अपवादभूताः ठयादयः वक्ष्यन्ते, तेभ्यः आवश्यकत्वं वर्तते अस्य सूत्रस्य, अस्य विधानस्य इति भाष्ये स्पष्टं। नाम अग्रे केचन अपवादाः उपस्थिताः भविष्यन्ति, तेषाम् अपवादानां बाधनाय तत्र अयमारम्भः अपेक्षितः। अतः तस्येदं तत्र भवः इत्यनेन एव गतार्थता स्यात्। नाम अस्मिन्नेव अर्थे ताभ्यामपि कार्यं क्रियमाणं स्यात्, परन्तु एतेन सूत्रेण एव प्रकृते कुतः उच्यते इति चेत् प्रकृत उदाहरणेषु अग्रे ठयादयः अपवादाः अग्रे उपस्थिताः भविष्यन्ति, एवं खलु। अणादीनां क्व सौपः तैङः कार्तः सौपम् इत्यादिषु ते अपवादाः यथा अपवादत्वेन न प्रवृत्ताः भवेयुः, तेषामपि बाधः प्रकृते स्यात्, तदर्थम् अयम् आरम्भः कृतः वर्तते। सम्यक्। विशेषस्तु यदा ते अपवादाः अस्माकं पुरतः उपस्थिताः भविष्यन्ति तदा ज्ञातः भविष्यति इतोपि अधिकः विशेषस्तु। सम्यक्। अतः सूत्रारम्भस्य प्रयोजनम् अस्त्येव। अग्रिमे प्रकरणेषु ठयादयः अपवादाः यत्र उपस्थिताः भविष्यन्ति तेषाम् अप्रवृत्त्यर्थम् अस्य चारितार्थ्यम् अग्रे अवगतं भविष्यति। भाष्ये स्पष्टं, नाम भाष्यकारैः तथा उच्यते इत्यर्थः। समीचीनम्। एतावान् विशेषः एतत् सूत्रगतः भवति। सम्यक्। अधुना वयम् अग्रिमं सूत्रम् अत्र प्रविशामः। अग्रिमं च सूत्रम् अत्र भवति एवम्। तदित्थं किमुच्यते चेत् बह्वचोन्तोदात्ताठिङ् इत्यस्ति। सूत्रस्य तत्र पदच्छेदः द्रष्टव्यः। तत्र बह्वचः इति एकं पदं वर्तते, पञ्चमी विभक्तेः एकवचनान्तं तद् भवति। अन्तोदात्तात् इति अपि पञ्चमी विभक्तेः एकवचनं भवति। ठञ् ठञ् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। ततः प्रकृते किं किम् अनुवर्तते इति द्रष्टव्यम्। ततः पूर्वं विग्रहमपि पश्यामः। बहवः अचः यस्मिन् सः बहुवच, तस्मात् बहुवचः। अन्तः उदात्तः यस्य सः अन्तोदात्तः, तस्मात् अन्तोदात्तात्। एवं रीत्या विग्रहः। तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः इत्यस्मात् सूत्रात् प्रकृते तानि सर्वाणि अपि पदानि अत्र अनुवर्तन्ते। तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः। सम्यक्। तत्र भवः इत्यस्य अनुवर्तनम् अस्ति, प्रत्ययः, परश्च
ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे इत्यादिकमपि सर्वं प्रकृते लभ्यते। समीचीनम्। सूत्रार्थः ज्ञेयः, व्याख्याता तत्र कथयति पश्यन्तु। अन्तोदात्तात् बह्वचः नाम तादृशः बह्वचशब्दः अथवा तादृशं बह्वचसुबन्तं यदन्तोदात्तत्वं भजते। अन्तोदात्तात् बह्वचः उक्तविषये ठञ् स्यात्। अन्तोदात्तात् बह्वचः नाम एवं बह्वच इति पञ्चमी अस्ति खलु, तादृशात् बह्वचकात् अन्तोदात्तात् ठञ् इति प्रत्ययो भवति उक्ते विषये। कः विषयः उक्तः? तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः इति, एवं खलु। तस्य व्याख्यानः अथवा तत्र भवः इत्यस्मिन् अर्थे तस्य व्याख्यानः इति अर्थः यदा ग्राह्यः तदा तु षष्ठ्यन्तात् प्रत्ययः भविष्यति। तत्र भवः इति अर्थः यदा कर्तव्यः तदा सप्तम्यन्तात् अग्रे प्रत्ययः भविष्यति। सम्यक्। तर्हि बह्वचकात् अन्तोदात्तात् व्याख्यातव्यनां नाम प्रातिपदिकेभ्यः ठञ् प्रत्ययो भवति इति तत्र अस्माभिः ज्ञातव्यम्। समीचीनम्। अग्रे तत्र उच्यते अणोपवादः इति। नाम अयं ठञ् अणः अपवादः वर्तते। अणं प्रबाध्य प्रवर्तते, व्याख्यात्रा उच्यमानमस्ति इदं। नाम औत्सर्गिकः अणं तमणं प्रबाध्य प्रवर्तते इत्यर्थः। सम्यक्। भवतु, सूत्रार्थोऽपि दृष्टः। उदाहरणम् अधुना पश्यामः। उदाहरणं कथयति पश्यन्तु। षत्वणत्वयोः विधायकं शास्त्रं षत्वणत्वम् इति। एवं खलु। कथं लक्षणया? षत्व नाम तद् शास्त्रं नाम सूत्रमपि वक्तुं शक्यते, अथवा षत्वाधिकारः तत्र कानिचन सूत्राणि, अणत्वाधिकारः तत्र कानिचन सूत्राणि। सः अधिकारः षत्वशास्त्रम् अथवा अणत्वशास्त्रम् इत्यादिनाम्ना अपि अस्माभिः व्यवहर्तुं शक्यते एव। एवं खलु। तर्हि तत्र किमुच्यते चेत् किं कथयति? मूले पश्यन्तु। षत्वणत्वयोर्विधायकं शास्त्रं षत्वणत्वं तल्लक्षणया। लक्षणया इदम् अत्र साध्यते। लक्षणावशात् षत्व अणत्वविधायकं शास्त्रमपि षत्वणत्वम् इति वक्तुं शक्यते। तथा प्रयोगाः लाक्षणिकाः दृश्यन्ते। सम्यक्। अग्रे कथयति तस्य व्याख्यानः तत्र भवो वा षात्वणत्विकः इति। तस्य व्याख्यानः इत्यस्मिन् अर्थे बह्वचोऽन्तोदात्तात् ठञ्। तर्हि पश्यन्तु, षत्वणत्व इति प्रातिपदिकं यद् वर्तते तस्य बह्वचकत्वं वर्तते एव खलु। अन्तोदात्तत्वमपि तस्य वर्तते, अतः तस्मात् ठञ् प्रत्ययः भवति। षत्वणत्व ठञ्। आदिवृद्धिः षात्वणत्व ठ। ठस्य इकादेशः षात्वणत्व इक। अलोपः षात्वणत्व इक षात्वणत्विक। सुप्रत्ययः सस्यरुत्विसर्गे सति षात्वणत्विकः इति तस्य व्याख्यानः ग्रन्थः। नाम षत्वणत्वस्य व्याख्यानः ग्रन्थः षात्वणत्विकः अपि भवति। षत्वणत्वे यः भवः तदपि षात्वणत्विकः भवति इति अर्थद्वयं पुरस्कृत्य इदानीम् अस्माभिः कानिचन सूत्राणि पठनीयानि सन्ति। तेषु इदम् एकं पठितम्, इतः प्राक्तनमपि पठितम्, इदमपि पठितम् इति। अयं कश्चन विशेषः सोदाहरणः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रं पश्यामः। अग्रिमं च सूत्रं भवति एवं। क्रतुयज्ञेभ्यश्च इति।
सूत्रे द्वे पदे स्तः। क्रतुयज्ञेभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तमिदं पदं भवति। च इति पदं तु अव्ययपदं भवति इति वयं जानीमः। कथं विग्रहः इति चेत् क्रतवश्च यज्ञाश्च क्रतुयज्ञाः तेभ्यः क्रतुयज्ञेभ्यः एवम् इतरेतरयोगद्वन्द्वसमासः अत्र भवति। सम्यक्। ततः प्रकृते किं किम् अनुवर्तते, कथं च कश्च सूत्रार्थः इति ज्ञेयं वर्तते। बह्वचोन्तोदात्ता ठञ् इत्यस्मात् सूत्रात् ठञ् इत्यनुवर्तते। क्रतुयज्ञेभ्यः इति पञ्चम्यन्तमस्ति सूत्रे इति तु उक्तमेव। अस्तु, अन्यत् किम् अनुवर्तते, तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः इति सूत्रं, तत्र भवः इति सूत्रं, प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा ये तत्सर्वमपि अत्र अनुवृत्त्या लभ्यते। समीचीनं। ताताः अग्रे अत्र उदाहरणं द्रष्टव्यं वर्तते। ततः पूर्वं मूले किम् उच्यते तदपि द्रष्टव्यं वर्तते। व्याख्याता किं कथयति तत् पश्यामः। सोमेति इति मूले कथ्यते, पश्यन्तु। सोमसाध्येषु यागेषु एतौ प्रसिद्धौ इति मूले उक्तं। नाम क्रतु अपि च यज्ञ इति शब्दद्वयविषये कश्चन विशेषः उच्यमानः वर्तते उदाहरणस्य उपस्थापनात् पूर्वं ग्रन्थकारेण। किं कथयति, सोमेति, तत्र पश्यन्तु। सोमसाध्येषु यागेषु एतौ प्रसिद्धौ कथयति अग्रे। सोमलताद्रव्यकयागेषु क्रतुशब्दः यज्ञशब्दश्च प्रसिद्ध इत्यर्थः। एवं खलु। यागाः वर्तन्ते केचन, तेषु सोमलताद्रव्यविशेषस्य प्रयोगः भवति। तादृशयागार्थे अथवा तादृशयागवक्तुं यः शब्दः प्रयुज्यते सः शब्दः क्रतुशब्दः यज्ञशब्दश्च प्रयुज्यते। सः प्रसिद्धः इत्यर्थः, नाम सः प्रसिद्धिमावहति इत्यर्थः। तर्हि प्रश्नः उत्पद्यते, नाम एषा स्पष्टता तु जाता खलु। सोमसाध्येषु यागेषु प्रसिद्धौ, नाम क्रतुशब्दः यज्ञशब्दश्च सोमयागसम्बन्धि यागेषु एतौ शब्दौ प्रयुज्येते। तत्र प्रसिद्धतया अनयोः व्यवहारः सोमयागनिमित्तं। तर्हि तत्र शङ्का क्रियते, तर्ह्यन्यतरग्रहणं व्यर्थम्, एवं खलु। अन्यतरस्य ग्रहणं तर्हि व्यर्थं खलु। क्रतु इत्यस्यैव ग्रहणं कुर्यात् अथवा यज्ञ इत्यस्यैव ग्रहणं कुर्यात्, समानार्थकत्वं भवति वा न वा। अन्यतरस्य नाम अपरस्य, एकस्यापेक्षया अपरस्यापेक्षया प्रथमस्य ग्रहणं व्यर्थं खलु। क्रतुः वा तत्र क्रतुभ्यश्च इति वा वदेत्, यज्ञेभ्यश्च इति वा वदेत्। तदेव अग्रे कथयति, बहुवचनेन स्वरूपग्रहणनिवृत्तेः इत्यतः। नाम बहुवचनग्रहणेन स्वरूपग्रहणस्य निवृत्तिः भविष्यत्येव खलु। वा न वा। नाम प्रकृते बहुवचनं तु एवमपि प्रयुक्तमेव वर्तते। एकमेव शब्दमादाय बहुवचनत्वस्य यदि प्रयोगं करोति तर्हि अपि तत्र स्वरूपशब्दग्रहणस्य निवृत्तिः भविष्यत्येव खलु। नाम क्रतु इत्यस्य रूपस्य अत्र ग्रहणं न विवक्षितं वर्तते, एवं खलु। अत्र तु कश्चन यागविशेषः क्रतुशब्दवाच्यः विवक्षितः वर्तते, न तु क्रतुशब्दः।
खलु बहुवचनेन स्वरूपग्रहणनिवृत्तेः स्वरूपस्य शब्दस्य स्वं रूपम् अत्र गृहीतं न भविष्यति। अतः अन्यतरस्य ग्रहणम् अत्र न कर्तव्यं। प्रकृते एकः एव कश्चन शब्दः यदि पठ्यते तर्हि सर्वापि मर्यादा रक्षिता भवति, अपेक्षितार्थः लभ्यते। किमर्थं तर्हि तत्र अन्यतरस्य ग्रहणं कृतं? क्रतुभ्यश्च इत्येव वदेत् अथवा यज्ञेभ्यश्च इत्येव वदेत्। क्रतुयज्ञेभ्यश्च इति वक्तव्यस्य का अपेक्षा इति एतादृशे पूर्वपक्षे उपस्थिते तत्र समाधीयते। किमिति चेत् अग्रे पश्यन्तु। तत्रेति इति खलु उक्तम्। तत्रेति गृह्यन्त इति मूले पश्यन्तु। तत्र अन्यतरोपादानेन नाम अन्यतरस्य प्रकृते ग्रहणेन सिद्धे नाम क्रतुभ्यः इति वदति स्म चेत् यज्ञेभ्यः इत्यर्थः तस्मिन्नेव अन्तर्भवति। यज्ञेभ्यश्च इति वदति स्म चेत् क्रतुभ्यश्च इत्यत्रैव सः अर्थः अपेक्षितः अन्तर्भवति स्म। अतः किमर्थं तत्र अन्यतरस्य ग्रहणं कृतं? तर्हि तदर्थमेव कथयन्नस्ति। नाम तत्र इति नाम तत्र अन्यतर उपादानेन सिद्धे नाम अन्यतरस्य ग्रहणेन सिद्धे एवं खलु। अग्रे पश्यन्तु। उभयोः उपादानसामर्थ्यात् उभयोः प्रकृते उपादानसामर्थ्यात् नाम ग्रहणसामर्थ्यात् क्रतु इत्यस्यापि यज्ञ इत्यस्यापि शब्दस्य ग्रहणसामर्थ्यात् उपादानं नाम ग्रहणसामर्थ्यात् असोमका अपि इह गृह्यन्ते। नाम असोमकाः यागाः ये सन्ति तेऽपि अत्र गृह्यन्ते। सोमयागाः एव अत्र ग्राह्याः इति नास्ति। असोमयागाः नाम सोमयागभिन्नाः यागाः अपि अत्र ग्राह्याः प्रकृतसूत्रे। एवं खलु। ठञ प्रत्ययस्य विधानार्थं तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः इत्यस्मिन् अर्थे। समीचीनं। तर्हि एषः सिद्धान्तः अत्र विवक्षितः वर्तते। एतदर्थम् अत्र अन्यतरस्यापि ग्रहणं कृतं वर्तते। तदेव अग्रे व्याख्याता कथयति। ततश्च इह क्रतुशब्देन सोमयागः यज्ञशब्देन तदितरयागाः विवक्षिताः इति भावः। क्रतुशब्देन तु सोमयागः अत्र विवक्षितः, यज्ञशब्देन च तदितरयागाः नाम सोमयागभिन्नयागाः प्रकृते विवक्षिताः सन्ति इति ज्ञापनाय अत्र भिन्नभिन्न समानार्थवाचकस्य शब्दद्वयस्य सूत्रे प्रयोगः कृतः वर्तते इति सिद्धान्तः अत्र प्रतिपाद्यते। सम्यक्। तेन किं? तेन अग्रे कथयति। एवञ्च सोमयागविशेषवाचिभ्यः तदितरयागविशेषवाचिभ्यश्च उक्तविषये ठञ् इत्यर्थः। उक्तविषयः नाम तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः इत्यस्मिन् विषये ठञ् इति प्रत्ययो भवति इत्यर्थः। नाम अयमर्थः एवं रीत्या अत्र अर्थः अस्माभिः ज्ञातव्यः इत्यर्थः। सम्यक्। इति अस्ति अत्र कश्चन विशेषः। सम्यक्। ततः अग्रे अत्र उदाहरणानि उच्यन्ते। तानि उदाहरणानि अस्माभिः सन्ति साधनीयानि। व्याख्यात्रा तु अग्रिमाणि एव उदाहरणानि उच्यमानानि सन्ति। वयं मूले पश्यामः। अग्निष्टोमस्य व्याख्यानः तत्र भवो वा आग्निष्टोमिकः स्पष्टम् उक्तम्। यतः अर्थद्वयमत्र अपेक्षितं खलु, अतः तथा उच्यमानं वर्तते। नाम अग्निष्टोमाख्यः यः यज्ञः तस्य व्याख्यानग्रन्थः इति अर्थः। अथवा
अग्निष्टोमाख्ये यज्ञे भवः यः सः इति वा अर्थः अत्र अस्माभिः ग्राह्यः। समीचीनं। तर्हि किं? तर्हि प्रकृते अग्निष्टोमस्य व्याख्यानः अग्निष्टोमे भवः इत्येवं द्विधा विग्रहे सति अग्निष्टोम इति षष्ठ्यन्तात् सप्तम्यन्तात् च क्रतुयज्ञेभ्यश्च इत्यनेन सूत्रेण ठञ् इति प्रत्ययो भवति। अग्निष्टोम ठञ्। अग्निष्टोम इक आदिवृद्धिः, आग्निष्टोम इक ततः यस्य चित्तनेन अकारलोपः आग्निष्टोम इक आग्निष्टोमिक सुप्रत्ययः सस्य ऋत्वविसर्गे सति आग्निष्टोमिकः इति रूपं तत्र भवति सिद्धम्। समीचीनम्। ततः अग्रिमम् उदाहरणमपि मूले वयं द्रष्टुं शक्नुमः। वाजपेयिकः इत्यस्ति। तत्र विग्रहः कथं? वाजपेयस्य व्याख्यानः ग्रन्थः अथवा वाजपेये भवः इति वा विग्रहः तत्र प्रस्तोतव्यः। वाजपेयः यागविशेषो भवति इति जानीमः वयम्। अतः अत्रापि इदानीं वाजपेय इति शब्दात् सप्तम्यन्तात् षष्ठ्यन्तात् सप्तम्यन्तात् च तस्य व्याख्यानः इति अर्थः यदा स्वीक्रियते तदा षष्ठ्यन्तता अस्य गृह्यते। अपि च तत्र भवः इति अर्थः यदा स्वीक्रियते तदा सप्तम्यन्तता अस्य स्वीक्रियते। अतः षष्ठ्यन्तात् सप्तम्यन्तात् च प्रकृते क्रतुयज्ञेभ्यश्च इत्यनेन सूत्रेण तत्र ठिङ् इति प्रत्ययो भवति। सम्यक्। वाजपेय ठञ् वाजपेय इक आदिवृद्धिः अलोपः वाजपेयिकः वाजपेयिका सुप्रत्ययः सस्य ऋत्वविसर्गे सति वाजपेयिकः इति रूपं तत्र सिद्धं भवति। समीचीनं। मूले पश्यन्तु अन्यत् रूपं राजसूयिकः इति। तत्र राजसूयस्य व्याख्यानः ग्रन्थः इति एकः विग्रहः, राजसूये भवः इति अपरः विग्रहः इति इत्थं द्विधा विग्रहे स्वीकृते प्रकृते तत्र राजसूये इत्यस्मात् शब्दात् राजसूयस्य व्याख्यानः ग्रन्थः राजसूये भवः इति अर्थद्वये क्रमशः षष्ठ्यन्तात् सप्तम्यन्तात् च क्रतुयज्ञेभ्यश्च इत्यनेन सूत्रेण ठञ् प्रत्ययः। अतः राजसूय ठञ् इक पर्जन्यवलक्षणप्रवृत्त्या आदिवृद्धिः अलोपः राजसूय इक राजसूयिक सुप्रत्ययः सस्य ऋत्वविसर्गे सति राजसूयिकः इति रूपं तत्र भवति सिद्धम्। समीचीनम्। ततः अग्रे अत्र उदाह्रियते पाकयाज्ञिकः पाकयज्ञिकः इति उदाह्रियते। अस्तु पश्यामः। तत्र पाकयज्ञस्य व्याख्यानः ग्रन्थः इति एकः विग्रहः, पाकयज्ञे भवः इति अपरः विग्रहः। समीचीनं। तर्हि तत्र पाकयज्ञ इति शब्दात् क्रतुयज्ञेभ्यश्च इत्यनेन सूत्रेण ठञ् प्रत्ययः। सम्यक्। इकादेशः पर्जन्यवलक्षणप्रवृत्त्या आदिवृद्धिः पाकयज्ञ इक भत्वात् अलोपः इक पाकयज्ञिक सुप्रत्ययः सस्य ऋत्वविसर्गे सति पाकयज्ञिकः इति रूपं तत्र भवति सिद्धम्। सम्यक्। ततः पाकयज्ञिकशब्दविषये व्याख्याता किमपि कथयन् अस्ति तत् पश्यामः। किं कथयति?
ततः पूर्वं तु पठितं खलु। एवञ्च सोमयागविशेषवाचिभ्यः तदिन्द्रयागविशेषवाचिभ्यश्च उक्तविषये ठञ् इत्यर्थः इति तु पठितम्। अग्रे उच्यते पाकयज्ञिक इत्यत्र पश्यन्तु। औपासनाग्निसाध्याः पार्वणस्थालिपाकादयः पाकयज्ञाः इति। नाम पाकयज्ञाः कीदृशाः भवन्ति तदत्र उच्यमानं वर्तते तेन तावदेव। औपासनाग्निसाध्यः नाम औपासनः यः अग्निः तेन ये साध्याः भवन्ति के पारणस्थालिपाकादयः इति क्षन्तव्यः। पार्वण इति न पार्वणस्थालिपाकादयः। पार्वणाः पर्वसूभवाः एते स्थालिपाकादयः ते अत्र पाकयज्ञाः इति विवक्षितं वर्तते। तेषां व्याख्यानो ग्रन्थः, तेषां पाकयज्ञानां व्याख्यानः ग्रन्थः भवति, अथवा तेषु भवः इति वा अर्थः अस्य क्रियते। कस्य? पाकयज्ञिक इति शब्दस्य। सम्यक्। एवमेव उदाहरणान्तरं प्रस्तूयते। नावयज्ञिकः, मूले पश्यन्तु, नावयज्ञिकः। तद् आदौ नवयज्ञः कः इति कथयति व्याख्याता। किं? नूतनद्रव्यकः आग्रयणाख्यः यज्ञः नवयज्ञः इति। तदेव नवयज्ञस्य व्याख्यानः इति, अथवा नवयज्ञे भवः इति अपि विग्रहः अत्र नाम अर्थान्तरे कर्तव्यः भवति विग्रहः। एवं खलु। तर्हि प्रकृते नवयज्ञस्य व्याख्यानः ग्रन्थः तदेव विग्रहः कृतः। तर्हि तत्र नवयज्ञ इत्यस्मात् शब्दात् क्रतुयज्ञेभ्यश्च इत्यनेन सूत्रेण तत्र ठञ् इति प्रत्ययो विधीयते। सम्यक्। इकादेशः आदिवृद्धिः अलोपः नावयज्ञिक सुप्रत्ययः सस्यऋत्विसर्गे सति नावयज्ञिकः इति रूपं तत्र भवति सिद्धम्। समीचीनम्। एतावान् विशेषः सूत्रेषु कश्चन प्रकृते सूत्रस्य उदाहरणेषु कश्चन प्रकृते वर्तते। इदानीम् अग्रे इतोपि कश्चन विशेषः अस्मिन् सूत्रे उच्यमानः वर्तते। तत् पश्यन्तु। किं कथयति चेत्, ननु पूर्वसूत्रेण सिद्धे किमर्थम् इदम् इत्यत आह इति। प्राक्तनेन सूत्रेण एव अयं विषयः सिद्धः भवति खलु, वा न वा? पूर्वसूत्रञ्च किं? बह्वचोन्तोदात्ताठ्ठिं। प्रकृते च यान्यपि उदाहरणानि अस्माभिः स्वीकृतानि तानि बह्वचकानि सन्त्येव खलु। बह्वचकानि सन्ति। तर्हि प्राक्तनसूत्रेण एव अपेक्षिते अर्थे प्रकृते प्रत्ययः वक्तुं शक्यते खलु ठञ्। अतः इदं सूत्रं कुतः? एवं खलु। अतः उच्यते मूले, व्याख्याता तत्र इङ्गितं करोति अनन्तोदात्तार्थ इति। ततः पूर्वम् अन्यदपि कथयति, बहुवचनं स्वरूपविधिनिरासार्थम् इति। नाम प्रकृते बहुवचनं कुतः प्रयुक्तं? नाम क्रतु अपि च यज्ञ इत्यनयोः द्वयोः स्वरूपस्य केवलस्य ग्रहणम् अत्र न स्यात्। केवलात् क्रतुशब्दादेव अयं ठञ् न स्यात्, अथवा यज्ञ इति केवलात् शब्दादेव यज्ञ इति ठञ् इति प्रत्ययः न स्यात्, केवलात् यज्ञ इति शब्दात्। तन्माभूत एतदर्थमत्र बहुत्वं प्रयुक्तं वर्तते इति तु मूले उक्तं। पूर्वं व्याख्यात्रापि उक्तमासीत्, तदपि अस्माभिः श्रुतमासीत्। मूले तु साक्षात् अत्र अधुना उक्तम्। सम्यक्। इदानीम् आगच्छन्तु अत्र किं कथयति नाम ननु पूर्वसूत्रेणैव सिद्धे किमर्थमिदमित्यतः अन्तोदात्तार्थ इति। एवं खलु। तर्हि तत्र पश्यन्तु,
मूले उक्तं किम् अन्तोदात्तार्थ आरम्भः कथै वाजपेयशब्दो मध्योदात्तः तैत्तरीयादौ प्रसिद्धः किमुक्तम् अनन्तोदात्तार्थ क्षन्तव्यः अन्तोदात्तार्थ इति न मूले उक्तम् अन्तोदात्तार्थ यत् अन्तोदात्तात् तु प्राक्तनसूत्रेण एव खलु ठञ् भवति एतेन तु अनन्तोदात्तादपि भवतु इति एतदर्थम् अयमारम्भः नाम इदं सूत्रम् आरब्धम् इत्यर्थः तदेव कथयन् अस्ति अन्तोदात्तार्थ इति नाम अग्रे कथयति वाजपेयशब्दः मध्योदात्तः तैत्तरीयादौ प्रसिद्धः नाम वाजपेयशब्दः यः वर्तते सः अन्तोदात्तः नास्ति इत्युच्यते सः मध्योदात्तः वर्तते कथयति यद्यपि अग्निष्टोमशब्दः अन्तोदात्त एव तैत्तिरीये इष्टः कः अग्निष्टोमशब्दः अग्रे कथयति नवयज्ञशब्दोऽपि षष्ठीसमासत्वात् समासस्वरेण अन्तोदात्त एव तथापि अन्यार्थम् इदम् अन्तोदात्तेष्वपि परत्वात् प्रवर्तते इति न दोषः इति वाजपेयशब्दः नवयज्ञशब्दः खलु अग्निष्टोमशब्दः नवयज्ञशब्दः एतेषाम् अन्तोदात्तत्वम् अस्ति एव तर्हि सूत्रं कुतः इति चेत् तदेव उक्तमेव खलु पूर्वमपि अनदन्तोदात्तार्थः अयं तर्हि तदेव उक्तवान् तथापि अन्यार्थम् इदम् अन्तोदात्तेष्वपि परत्वात् प्रवर्तते इति न दोषः इति खलु तथापि अन्यार्थम् इदम् अनन्तोदात्तार्थम् अपि इदं यद् वर्तते तद् अन्तोदात्तेष्वपि परत्वात् प्रवर्तते इति न दोषः नाम परत्वात् तस्य अन्तोदात्तेष्वपि प्रवृत्तिः भवति अनन्तोदात्तेषु तु प्रवृत्तिः भवत्येव अतः कृत्वा प्रवृत्ते दोषः नास्ति इति कथयति अन्यार्थमिति नाम अनन्तोदात्तार्थम् इदं वस्तुतः वर्तते अनन्तोदात्तार्थः अयम् आरम्भः वस्तुतः वर्तते तद् साक्षात् मूले उक्तमेव खलु अयम् आरम्भः व्याख्यात्रा तु किम् उच्यमानमस्ति चेत् तदेव तथापि अन्यार्थम् इदम् अन्तोदात्तेष्वपि परत्वात् प्रवर्तते नाम अन्यार्थम् नाम अनन्तोदात्तार्थं नाम अन्तोदात्तत्वं यस्य नास्ति तदर्थम् इदं प्रवर्तते परन्तु अन्तोदात्तेष्वपि परत्वात् तस्य प्रवृत्तिः भवति इति तत्र सिद्धान्त्यते यद्यपि प्राक्तनसूत्रेण सिद्धम् आसीत् परन्तु प्राक्तनसूत्रं तु अनन्तोदात्तेषु व्यवस्थां न कर्तुं शक्नोति अन्तोदात्तेषु एव व्यवस्थां कर्तुं शक्नोति इत्यपि स्मर्तव्यं तथापि क्रतुवाचकाः यज्ञवाचकाः ये वर्तन्ते शब्दाः तेषु तु अस्मादेव सूत्रात् वक्तव्यः ठञ् कुतः परत्वात् अन्तोदात्तार्थेष्वपि इत्यर्थः अनन्तोदात्तार्थेषु तु साक्षात् प्रयोजनम् उक्तमेव सम्यक् इति वर्तते कश्चन विशेषः अत्र समीचीनं तदधुना वयम् अग्रे पठामः नाम एतत् सूत्रगतः विशेषः अत्रैव समाप्तिं गतः इदानीम् अग्रिमं सूत्रं वयं पश्यामः अग्रिमं सूत्रं भवति तत्र अध्यायेष्वे वर्षेः इति सूत्रस्य पदच्छेदो द्रष्टव्यः तत्र अध्यायेषु इति एकं पदं भवति सप्तमी विभक्तिः भवति एकवचनं च तत्र भवति द्वितीयं पदं भवति एव तदिदम् अव्ययपदं भवति
तृतीयं पदं भवति ऋषेः। ऋषेः इति पञ्चम्यन्तं भवति, पञ्चमीविभक्तेः एकवचनान्तं पदं भवति। समीचीनम्। तत्र अस्य सूत्रस्य अर्थः कर्तव्यः, परन्तु ततः पूर्वं प्रकृते किं किम् अनुवर्तते इत्यपि द्रष्टव्यम्। पदपरिचयस्तु ज्ञातः, विग्रहः नास्ति, अतः उच्यते, अतः तत्र अनुवृत्तिः अधुना द्रष्टव्या। तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः इति पदं, ततश्च तत्र भवः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद् वा शेषे इत्यादिकं सर्वमपि प्रकृते लभ्यते, नाम अनुवर्तते इति। सम्यक्। ततः सूत्रस्य अर्थः द्रष्टव्यः। सूत्रस्य च अर्थः तत्र ग्रन्थकारेण स्वयमेव मूले कृतः वर्तते। तत्र भवन्तः पश्यन्ति चेत् किमुक्तम् इति चेत् सूत्रार्थमादौ पश्यामः। ऋषिशब्देभ्यः लक्षणया व्याख्येयग्रन्थवृत्तिभ्यः भवे व्याख्याने च अध्याये ठञ् स्यात्, नाम ठञ् इति प्रत्ययो भवति। अस्य सूत्रस्य अर्थः कस्य? अध्यायेष्वेव वर्षेः इत्यस्य सूत्रस्य अर्थः। सम्यक्। इतोपि सरलतया, नाम अयमर्थः मूले एव उक्तः वर्तते। इतोपि सरलतया यदि अर्थं कथयामः तर्हि व्याख्यानः ग्रन्थः, अपि च तत्र भवः इत्यस्मिन् अर्थे षष्ठ्यन्तात् सप्तम्यान्तात् च प्रातिपदिकात् ऋषिवाचक तत् षष्ठ्यन्तम् अथवा सप्तम्यन्तं कीदृशं ऋषिवाचकं, तादृशात् ऋषिवाचकात् तत्र कः प्रत्ययः भवति? ठञ् इति प्रत्ययः भवति इति भवति अस्य सूत्रस्य अर्थः। समीचीनम्। अर्थः ज्ञातः। इदानीम् उदाहरणं द्रष्टव्यम्। तद् उक्तं खलु, ऋषिशब्दः लक्षणया व्याख्यानग्रन्थवृत्तिभ्यः भवे व्याख्याने चाध्याये ठञ् स्यात्। किमुक्तं महोदय? ऋषिशब्दः लक्षणया व्याख्येयग्रन्थवृत्तिभ्यः इत्युक्तं खलु। नाम क्षन्तव्यः, ऋषिशब्देभ्यः लक्षणया इति उच्यते। लक्षणया नाम कोऽर्थः? तद् उदाहरणे स्पष्टीभविष्यति। नाम ऋषेः यन्नाम तदेव नाम तस्य ग्रन्थस्यापि भवति। कथं? लक्षणया। लक्षणया एतादृशानि कार्याणि अपि तत्र क्रियन्ते। एवं खलु। अतः तत्र तदेव सूत्रार्थे पुनः अवधानं कर्तव्यं। नाम लक्षणया ऋषिवाचकाः शब्दाः ये व्याख्येयग्रन्थार्थे प्रयुज्यन्ते तेभ्यः तस्य व्याख्यान इत्यर्थे, अपि च तत्र भवः इत्यस्मिन् अर्थे ठञ् इति प्रत्ययो भवति इति सूत्रस्य अर्थः। समीचीनम्। अतः तत्र उदाहरणं पश्यन्तु। उदाहरणे स्पष्टता भविष्यति। व्याख्याता उच्यते वसिष्ठेन दृष्टो मन्त्रः वासिष्ठ इति लक्षणया इति भावः। मूले पश्यन्तु, वसिष्ठेन दृष्टः मन्त्रः वसिष्ठः, वासिष्ठ इति न, वसिष्ठ इत्येव।
वसिष्ठेन यः मन्त्रः दृष्टः सः वसिष्ठः एव भवति। तस्य व्याख्यानः अथवा तत्र भवः वा वासिष्ठिकः अध्यायः इति। एवं खलु। तदेव अग्रे कथयति कश्चिद् ग्रन्थविशेषोऽयं वासिष्ठिकः अध्यायः। तर्हि वसिष्ठ इति शब्दाद् अध्यायेष्वेव वर्षेः इत्यनेन सूत्रेण ठञ् इति प्रत्ययो भवति। वसिष्ठ ठञ् वसिष्ठ इका एवं खलु। आदिवृद्धिः अलोपः वासिष्ठ इक वासिष्ठिका सुप्रत्ययः सस्य ऋत्विसर्गे सति वासिष्ठिकः। तर्हि वसिष्ठेन यः दृष्टः मन्त्रः तस्य व्याख्यानोऽपि वासिष्ठ नाम तस्य व्याख्यानः ग्रन्थः अपि वासिष्ठिकः इति प्रयोगः भवति। तत्र भवः अपि वासिष्ठिकः इत्येव प्रयोगः भवति इति अस्माभिः तत्र अवधानं कर्तव्यम्। समीचीनं। ततः व्याख्यात्रा इदं तु उक्तमेव कश्चिद् ग्रन्थविशेषोऽयम् इति। ततः प्रकृते अग्रे उच्यते। अग्रे अन्यदपि उदाहरणमत्र दीयते, नाम प्रत्युदाह्रियते। किम्? अध्यायेषु किम्? अतः सूत्रे उक्तमस्ति खलु किम्? अध्यायेषु एव ऋषेः इति। नाम तस्य व्याख्यानः ग्रन्थः अध्यायत्वेन परिगण्यमानः भवेत्, अथवा तत्र भवः इत्यस्मिन् अर्थे अध्यायार्थः तत्र गम्यमानः स्यात्। एवं खलु। एवं खलु। अतः प्रत्युदाह्रियते किम्? अध्यायेषु किं वासिष्ठीरिक् इति। प्रकृते अध्यायार्थः नास्ति, प्रत्यये तु ऋगर्थः वर्तते। ऋक् च का भवति इति वयं जानीमः। एवं खलु। ऋच् अथवा ऋक् मूलशब्दः ऋच् इति भवति, तेन ऋग्वेदार्थः अपि गम्यते खलु। तदेव तत्र व्याख्याता कथयति ऋचः अध्यायसमाख्याभावात् न ठञ् इति भावः। ऋक् अध्यायो न भवति, अध्यायः भिन्नः, ऋक् भिन्ना। अतः प्रकृते तु अध्यायेष्वेव अध्यायेषु एव ऋषेः इत्यनेन तु तस्य व्याख्यानः तत्र भवः इत्यनेन तदा एव ठञ् प्रत्ययः विधेयः, यदा अत्र कश्चन अध्यायविशेषः गम्यमानः भवति, नान्यथा अध्यायार्थः अत्र गम्यमानः स्यात् इति अवधानम् अत्र विशेषेण भवति कर्तव्यम्। सम्यक्। ततः तत्र अस्मिन् सूत्रे तु अयमेव एतावानेव विशेषः वर्तते। प्रत्युदाहरणं दृष्टम्। अग्रिमं सूत्रमिदानीं प्रवेष्टव्यम्। सूत्रं भवति एवं पौरोडाशपुरोडाशातिष्ठन् इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। तत्र पौरोडाशपुरोडाशात् इति एकं पदं भवति। पञ्चमी विभक्तिः अत्र वर्तते, एकवचनं च भवति। ततः ष्ठन् इति अन्यः प्रत्ययः वर्तते। प्रथमाविभक्तेः नाम अन्यत् पदं वर्तते, प्रथमाविभक्तेः एकवचनं तत्र भवति। प्रथमे पदे अत्र विग्रहः ज्ञेयः अथवा कर्तव्यः। पौरोडाशश्च पुरोडाशश्च
पौरोडाशपुरोडाशं तस्मात् पौरोडाशपुरोडाशात् एवं रीत्या अत्र समाहारद्वन्द्वः भवति। समाहारद्वन्द्वात् पञ्चमी विभक्तेः एकवचनम् अत्र भवति। सम्यक्। ततः किं किम् अनुवर्तते इति द्रष्टव्यम्। तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः इति सूत्रं। तत्र भवः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे एते अधिकाराः अत्र अनुवर्तन्ते। समीचीनम्। ततः सूत्रार्थः कर्तव्यः। सूत्रार्थः कः इति चेत् पौरोडाश इति शब्दात् पुरोडाश इति शब्दाच्च पौरोडाश पुरोडाश अनयोः भेदः दृश्यते किल। एकत्र आदिवृद्धिः श्रूयते, अपरत्र सा न दृश्यते, श्रूयते वा। पौरोडाश पुरोडाश इति आभ्यां शब्दाभ्यां तस्य व्याख्यानः तत्र भवः इत्यस्मिन् अर्थे, तस्य व्याख्यानः ग्रन्थः अथवा अपि च तत्र भव इत्यस्मिन् अर्थे ष्ठन् इति प्रत्ययो भवति। तस्य व्याख्यानः इति अर्थः यदा विवक्षितः तदा तु षष्ठ्यन्तात् प्रत्ययः, तत्र भवः इति अर्थः तदा तु सप्तम्यन्तात् अर्थः इति सर्वत्र अस्माभिः ज्ञातव्यम्। ततः प्रकृते व्याख्यातारमादौ अनुसरामः। किं कथयति? अनुवृत्त्यादिकं तु सर्वं स्वीकृतं, सूत्रार्थोऽपि कृतः। कथयति उक्तविषये इति शेषः। नाम कः विषयः उच्यमानः वर्तते? तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः। तत्र तत्र भवः इत्यपि अन्तर्भवति इति अनुपदमेव उच्यमानम् अस्ति। समीचीनम्। ततः कथयति पुरोडाशेति व्याख्याता। मूले द्रष्टव्यं। किं कथयति? पुरोडाशसहचरितो मन्त्रः पुरोडाशः, स एव पौरोडाशः। ततष्ठन् पौरोडाशिकः पुरोडाशिकः इति रूपद्वयम्। आदौ पुरोडाशसहचरितः मन्त्रः पुरोडाशः इति किमुच्यमानम् अस्ति? तत्र व्याख्याता कथयति तस्य व्याख्यानं किम्? पुरोडाशशब्दसहितः मन्त्रः लक्षणया पुरोडाशः इत्युच्यते इत्यर्थः। अयमपि प्रयोगः लक्षणया साध्यते। स एव पौरोडाशः इति कथयति प्रज्ञादित्वात् स्वार्थे अण् इति भावः। एवं खलु पुरोडाश एव पौरोडाशः, अत्र प्रज्ञादित्वात् स्वार्थे अण् प्रत्ययो भवति इत्यर्थः। एवं किल। तर्हि उक्तेषु अर्थेषु प्रकृते ष्ठन् प्रत्ययः भवति पौरोडाशशब्दात्। पौरोडाशष्ठन् तदेव व्याख्याता अग्रे कथयन्नस्ति पौरोडाशिक इति पौरोडाशात् ष्ठनि रूपं। तर्हि पौरोडाश इति शब्दात् ष्ठन् प्रत्ययः, तस्य ठ इति अवशिष्यते। पौरोडाश ठ पौरोडाश ठ इत्यवस्थायां तस्य ठकारस्य इकादेशः पौरोडाश इक। ततः शकारोत्तरवर्तिनः अकारस्य लोपः पौरोडाश इक पौरोडाशिक इति रूपं सिद्धं भवति। अपरं रूपं पुरोडाशिक इत्युक्तम्। कथयति पुरोडाशशब्दात् ष्ठनि रूपं। यत्र पुरोडाश इति शब्दः एव केवलः स्वीक्रियते तदापि ष्ठनि सति ठकारस्य इकादेशः आदिवृद्धिप्रसङ्गस्तु अत्र नास्ति एव। अतः पुरोडाशिक सुप्रत्ययः सस्य ऋत्विसर्गः सति पुरोडाशिक इति रूपं सिद्धं भवति। व्याख्याता तत्र कथयति नाम प्रत्यये ष्ठनि षित्कर्णस्य प्रयोजनं किं तद् कथयति। षित्वात् ङीष्, अतः स्त्रीत्वविवक्षायां पौरोडाशिकी पुरोडाशिकी इति रूपद्वयं भवति उक्तेषु अर्थेषु, परन्तु स्त्रीत्वविवक्षायां। समीचीनम्। इति
एतावान् विशेषः एतत् सूत्रगतः भवति। एतेन सूत्रेण एव अद्यतनपाठः अत्र उपसंह्रियते, मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अस्माकं क्रमे तद्धितेषु शैशिकप्रकरणस्यास्य अयं षड्विंशः पाठः समाप्तिं गतः।